अथ केनोपनिषत् चतुर्थः खण्डः। सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति। तस्माद्वा एते देवा अतिधरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रस्ते ह्येनन्नेदिष्टं पस्पर्शुस्ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति। तस्माद्वा इन्द्रोऽतिधरामिवान्यान् देवान् स ह्येनन्नेदिष्टं पस्पर्श स ह्येन प्रथमो विदाञ्चकार ब्रह्मेति। तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इत्येन्यमीमिषदा इत्यधिदैवतम्। अथाध्यात्मं यदेतत् गच्छतेव च मनोनेन चैतदुपस्मरत्यभीक्ष्णगुं संकल्पः। तद्धतद्वनं नाम तद्वनमित्युपासितव्यं स य एतदेवं वेदाभिहैनगुं सर्वाणि भूतानि संवाञ्छन्ति। उपनिषदं भो ब्रूहीत्युक्तात उपनिषद् ब्राह्मे वावत उपनिषदमब्रूमीति। तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम्। यो वा एतामेवं वेदापहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्।